जय बुद्धदेव। जो व्यक्ति इस दिव्य मंत्र का 108 बार श्रवण या जाप करता है उसे बुध ग्रह की शांति, बुद्धि, वाणी की शक्ति, विद्या और व्यापार में सफलता प्राप्त होती है। यह मंत्र जीवन में वाणी की मिठास, विवेक और मानसिक स्थिरता देता है। आप इसे पूरे मन से सुने और जाप करें। केवल सुनने मात्र से भी आपको लाभ मिलेगा। अब हम प्रारंभ करते हैं यह दिव्य जाप। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां सिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्र। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यं रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। स्यां शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। श्याम शिरालस्य कलाविधिज्ञः कौतूहली कोमलवाग्विलासी रजोधिको मध्यम रूपधृक् सयादातार्मनेत्रो द्विजराजपुत्रः। आपने इस दिव्य मंत्र का 108 बार जाप किया। अब इस मंत्र की शक्ति आपके जीवन में फलित होगी। आपकी वाणी में मधुरता, मन में स्थिरता और कर्म में विवेक आएगा। बुध देव का आशीर्वाद सदा आपके साथ बना रहे। यदि आपको इस जाप से लाभ मिला हो तो इसे अपने प्रियजनों के साथ साझा करें, लाइक करें, चैनल को सब्सक्राइब करें और बेल दबाकर अगला जाप मिस ना करें। ओम बुद्धाय नमः। जय बुद्ध देव।